व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके विषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयात्तनघमहिमा मानसे वागधीश। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्यव्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य चतुर्थाध्यायस्य द्वितीयपादस्य व्याख्यानं प्रचलति। अद्य गोत्रोक्षोष्ट्रो रभ्रराजराजन्यराजपुत्रवत्स मनुष्यादाद्भूय केदारादियं च ब्राह्मणमाडववाडवाद्यन् ग्रामजनबन्धुभ्यस्तल खण्डिकादिभ्यश्च एतेषां सूत्राणां व्याख्यानं भवति। यथा व्याख्यानक्रमं भवन्तः जानन्ति। पूर्वं काशिका दृष्ट्या विचारः भवति, अनन्तरं महाभाष्यदृष्ट्या विचारः भवति। पूर्वं यत् सूत्रं वर्तते गोत्रोक्षोष्ट्रो रभ्रराजराजन्यराजपुत्रवत्समनुष्याजाद्भूय इति सूत्रस्य कः अर्थः, कस्मिन् अर्थे अनेन सूत्रेण प्रत्ययः विधीयते तावत् काशिकाकारः वदति। यत् गोत्र उक्ष उष्ट्र रभ्र तत्र गोत्र उक्ष उष्ट्र उरभ्र राज राजन्य राजपुत्र वत्स मनुष्य अज एतेभ्यः शब्देभ्यः तस्य समूहः इत्यर्थे भूय प्रत्ययः भवति। अपत्याधिकारात् अन्यत्र लौकिकं गोत्रम् अत्र गृह्यते, अपत्यमात्रं न तु पौत्रप्रभृत्येव। अर्थात् अत्र गोत्रशब्देन अपत्यमात्रं गृह्यते लौकिकं गोत्रं। पौत्रप्रभृति गोत्र अपत्यं पौत्रप्रभृति गोत्रं यत् यत् पारिभाषिकः गोत्रशब्दः यः वर्तते तस्य ग्रहणम् अत्र न भवति। अत्र विग्रहः यथा अत्र गोत्रवाची इति शब्दः अत्र वर्तते। उपगो रपत्यम् औपगवः। अत्र गोत्रप्रत्ययान्तः अपत्यार्थे अत्र अणप्रत्ययः सञ्जातः वर्तते तस्यापत्यम् इति सूत्रेण। तेन औपगवः इति रूपं सिद्ध्यति। तादृशात् गोत्रप्रत्ययान्तात् औपगवशब्दात् औपगवानां समूहः इत्यर्थे अत्र भूय प्रत्ययकृते सति औपगवम् इति रूपं जायते। एवमेव अत्र कापटवं कापटवकम् इति शब्दः वर्तते। अत्र शब्दः यः वर्तते कपटु शब्दः। कुत्सितः पटुः कपटुः। अत्र तत्र कपटोः अपत्यं कापटवः। कापटवानां समूहः कापटवकम् एवं रूपेण तस्य विचार। एवमेव उक्षण शब्दः। उक्षणः उक्षणां समूहः औक्षकम्, उष्ट्राणां समूहः औष्ट्रकम्, उरभ्राणां समूहः औरभ्रकम्, राज्ञां समूहः राजकम्, राजन्यानां समूहः राजन्यकम्, पुत्राणां समूहः राजपुत्रकम्, वत्सानां समूहः वात्सकम्, मनुष्याणां समूहः मानुष्यकम्,
एवं अजानां समूह आजकम एवं रूपेण एते सर्वे शब्दाः अत्र साधिताः सन्ति भूयि प्रत्यय कृते सति। अग्रे तत्र कथयति यत् प्रकृत्याके राजन्य मनुष्य युवानः इति यलोपो न भवति। अत्र राजन्य शब्दः मनुष्य शब्दः युव शब्दः अत्र यकार लोपः न भवति आपतस्तते नाति सूत्रेण निपातनात्। तो एवं रूपेण अर्थात प्रकृति भाव प्रकृत्या अके अर्थात गुण प्रत्यय विषय राजन्य शब्दः मनुष्य शब्दः युवन शब्दः अत्र यलोपः न भवति आपतस्तते नाति सूत्रेण। वृद्धाच्चेति वक्तव्यम् अर्थात वृद्ध शब्दादपि भवति। वृद्धानां समूहः वार्धकम् इति प्रत्यय कृते सति एतत् रूपं निष्पद्यते। तो एवं एतत् सूत्रस्य व्याख्यानं काशिका ग्रन्थे वर्तते। अधुना वयं तत्र भाष्य दृष्ट्या एतस्य सूत्रस्य विषये विचारं कुर्मः यत् कीदृशः विचारः अत्र समागतः भाष्ये एतस्मिन् सूत्रे। तत्र तावत् भाष्यकारः कथयति केवलं तत्र वृद्धाच्च इति तत्र अपूर्णपूर्वकम् एतद्वार्तिकं वर्तते। यतो हि गोत्रादिषु तत्र वृद्धशब्दस्य पाठः नास्ति। अत्र वार्तिककारः कथयति वृद्धाच्च वृद्धशब्दस्यापि भूय विषये ग्रहणं करणीयम् वृद्धानां समूहः वार्धकम् इति रूपस्यापि सिद्धिः यथा स्यात्। एतद्विषये अग्रे तावत् एकदेशी वार्तिकं वर्तते। अयः भूय विप्रतिषिद्धम् अयः भूय भवति पूर्वविप्रतिषेधेन अयः अवकाशः तत्र कपोतः कापोतं भूयः अवकाशः गुलुचुकायनिः ग्लौचुकायनकम् हि उभयं प्राप्नोति औपगवकं कापटवकम् अत्र भूय भवति पूर्वप्रतिषेधेन स तर्हि पूर्वप्रतिषेधो वक्तव्यः न वक्तव्यः वक्ष्यते तत्पूर्वोऽपि भूय परम अयं बाधते इति अथवा इष्टवाची परशब्दः विप्रषेधे परम यदिष्टं तद्भवति इति। तात्पर्यम् इदमस्ति यत् अत्र एतद् विषये पूर्वं तत्र अय प्रत्ययस्य प्राप्तिः अत्र कथिता वर्तते। अय इति प्रत्ययः केन विहितः पूर्वं वर्तते येन अत्र प्राप्तिः भवितुमर्हति एतद् विषये तत्र विचार्यते पूर्वम्। अत्र इतः पूर्वं यत् सूत्रं वर्तते तत्र अय प्रत्ययस्य प्राप्तिः अत्र एकं सूत्रं तत्र अग्रे आगतमस्ति द्वैपवैयाघ्राद्वै तस्मादेव अत्र अय प्रत्ययस्य अनुवृत्तिः अत्र क्रियते। अनुवृत्ति सामर्थ्यात् अत्र अय प्रत्ययस्य प्राप्तिः तत्र भवितुमर्हति इति धिया अत्र अयं प्रश्नः उपस्थापितः यत् अत्र अय प्रत्ययः भवति अयः स्थाने भूय इति आदेशः अयः तत्र पूर्वप्रतिषेधेन अत्र भूय प्रत्ययः भवति। एवं रूपेण अत्र वार्तिकारेण अत्र एकेन पक्षेन अत्र उपस्थं तत् एतच्च अयं तत् सिद्धान्तपक्षः नास्ति। तत्र भूय अयः अवकाशः कपोतः कापोतम् इति वर्तते। एवं अत्र भूयः अवकाशः
ग्लौच कायनकम इति वर्तते ग्लुच कायन इति शब्दात् अत्र औपगमकम कापटवकम अत्र उभयोः प्राप्तिर्भवति भूय प्रत्ययस्य प्राप्तिर्वर्तते अय प्रत्ययस्यापि प्राप्तिर्वर्तते अत्र भूय प्रत्ययः भवति पूर्व प्रतिषेधेन अत्र भवति प्रश्नः भवति स तर्हि पूर्व प्रतिषेधः वक्तव्यः वा न वा वक्तव्यः भाष्यकारः कथयति अत्र न वक्तव्यः यतो हि अग्रे तत्र कथ्यते वक्ष्यते तत् पूर्वो विभूय परम अयं बाधते अग्रे तत्र भाष्यकारः कथयति स्वयमेव सम्पादयिष्यामः यत् पूर्वोऽपि भूय प्रत्ययः परमपि अय प्रत्ययं बाधते इति अथवा अस्माकं यः पूर्व प्रतिपादितः सिद्धान्तः वर्तते यदि विप्रतिषेधे परं कार्यम् इत्यत्र परं शब्दः परस्य बोधकं नास्ति अभी तो पर शब्द अत्र इष्टवाची वर्तते विप्रतिषेधे परं कार्यं सूत्रेऽपि अत्र एतादृशं प्रतिपादनं जायते पूर्वप्रतिषेधे विषमम् उत्थाय तत्र भाष्यकारेण उपस्थापितः अत्र विप्रतिषेधे परं कार्यम् इत्यत्र परशब्दः परं कार्यं नाम इष्टं कार्यं परशब्दः यथा पर तत्र परत्वस्य वाची वर्तते तथैव इष्टस्यापि वाची वर्तते अतः परशब्दस्य इष्टवाचित्वात् अत्र अनेन तत्र विप्रतिषेधे परं भवति इष्टं भवति इष्टं च क्वचित् तत्र पूर्वशास्त्रं भवति क्वचित् च परशास्त्रं भवति तो यत् शास्त्रम् इष्टं वर्तते तस्यैव शास्त्रस्य तत्र विधानं तत्र भवति तेन अत्र किं तत्र इष्टं वर्तते अत्र इष्टं पूर्वशास्त्रं वर्तते येन शास्त्रेण अत्र भूय प्रत्ययस्य विधानं भवति अतः अत्र भूय शास्त्रस्य एव अत्र भूय विधायक शास्त्रस्य अत्र भवति तत्र विधानं तेन अत्र भूय प्रत्ययः भवति एवं रूपेण एतस्य समाधानम् अत्र भगवता भाष्यकारेण अत्र दत्तम् अग्रे तावत् विचारः भवति ठक्तु विप्रतिषेधात् ठक्तु भवति विप्रतिषेधेन ठक् प्रत्ययः भवति विप्रतिषेधेन अत्र ठकः अवकाशः सक्तु साक्तुकम् अत्र साक्तुकम् इति अवकाशः वर्तते ठक् प्रत्ययस्य अत्र सक्तु शब्दात् ठक् प्रत्ययः ईसुस्तान्तात् कः इति सूत्रेण ठकस्थाने क इति आदेशे आदिवृद्धौ सत्यां साक्तुकम् इति रूपं वर्तते एवम् अयः अवकाशः अत्र वर्तते तत्र कापोतम् इति अत्र आपूपिकं शाष्कुलिकम् अत्र उभयोः प्राप्तिर्भवति अ इत्यस्य प्राप्तिः भवति ठक् इत्यस्य प्राप्तिर्भवति आपूपिकं शाष्कुलिकं मौदकिकम् अत्र ठक् प्रत्ययः विप्रतिषेधेन भवति एवं रीत्या अत्र एतस्य शब्दस्य विधानम् अत्र तथा कृतं वर्तते एवं रूपेण अत्र तादृशः विचारः आगतः अत्र प्रदीपकारः कथयति शक्तु शब्दः तुन् प्रत्ययान्तात् आद्युदात्तः षष्कुली शब्दः गीषन्तः अन्तोदात्तः अन्तोदात्वात् अनुदात्तादिः भवति अस्माद् हेतुः अत्र अय प्रत्ययस्य अनुदात्तादिमादाय अत्र अय प्रत्ययः प्राप्नोति एवमेव कपोत शब्द विषयेपि कपोत शब्दः लघावन्ते द्वयोश्च बभ्वो गुरुः
इति मध्योदात्तात् अनुदात्तादि भवति, अतः अनुदात्तादि आदाय अत्र अय प्रत्ययस्य प्राप्ति भवति। अत्र तस्य स्थाने अत्र विप्रतिषेधेन ठक् प्रत्ययः आपूपिकम् इत्यादिषु शाष्कोलिकम् इत्यादिषु अथ च कापोतम् इत्यत्र अय प्रत्ययस्य प्राप्तिर्भवति। तत्र उभयत्र अय प्रत्ययं प्रवाद्य विप्रतिषेधेन अत्र औपगवकम् इत्यत्र भूय प्रत्ययस्य प्राप्तिर्भवति। भूय प्रत्ययस्य विधानं भवति। आपूपिकं शाष्कुलिकम् इत्यत्र ठग् प्रत्ययस्य विधानं भवति। एवं रूपेण एतद् व्याख्यानम् अत्र जातम्। अनेन अत्र स्पष्टं भवति यत् भाष्यकार मते अत्र साक्षात् अनेन सूत्रेण भूय विधानम एव सिद्धांत सम्मतं वर्तते। अयः प्रवाद्य अत्र विधानं यत् चिन्तितं वर्तते तस्य आवश्यकता नास्ति। स्वयमेव अनेन सूत्रेण तत्कार्यं जायते। ठगादि विषये तु तथा वक्तुं शक्यते। एवं रूपेण अत्र विचारः सिद्धः भवति। अग्रे तावत् सूत्रं वर्तते केदाराद् यञ् च। अत्र काशिकाकारः तस्य व्याख्यानं वदति। केदार शब्दात् यञ् प्रत्ययः भवति, चकारात् वुय् प्रत्ययः भवति, तस्य समूहः इत्येतस्मिन् विषये। अत्र अचित्तलक्षणस्य ठकः अपवादः। अत्र सूत्रे अत्र अचित्तलक्षणस्य अत्र ठकः प्राप्ति आसीत् तं प्रवाद्य केदारात् यञ् च इति सूत्रेण अत्र यञ् प्रत्ययः भवति केदार शब्दात्, चकारात् वुय् प्रत्ययोऽपि भवति। तेन केदाराणां समूहः इति विषये अत्र यदा यञ् प्रत्ययः तदा कैदार्यम् इति रूपं भवति, यदा वुय् प्रत्ययः तदा कैदारकम् इति रूपं भवति। अत्र अयम् अत्र प्रत्ययद्वयं पर्यायतः भवति इति ज्ञातव्यं वर्तते। गणिकायाश्च यञ् वक्तव्यः। गणिका शब्दादपि तस्य समूहः इत्यर्थे अत्र यञ् प्रत्ययः भवति। गणिकानां समूहः गाणिक्यम् एवं रूपेण एतस्यापि सिद्धिः अत्र कृता वर्तते काशिकाकारेण। भाष्ये तावत् कीदृशः विचारः उच्यते। भाष्ये केदाराद् यञ् च इति सूत्रे केवलं गणिकायाश्च इत्येव वार्तिकम् अत्र व्याख्यातं वर्तते। गणिकायाश्च इति वक्तव्यं। गणिकानां समूहः गाणिक्यम् इत्येव वर्तते। किमपि अतिरिक्तं चिन्तनम् अत्र नास्ति। अत्रापि अत्र गणिका शब्दस्य ग्रहणाय एव अत्र गणिकायाश्च इति वार्तिकम् अत्र व्याख्यातं वर्तते भगवता भाष्यकारेण वार्तिककारेण। अग्रे तावत् सूत्रं वर्तते ब्राह्मण माडव बाडवादियन्। एतस्य सूत्रस्य व्याख्यानं काशिका ग्रन्थे अस्ति यत् ब्राह्मण शब्दात् माडव शब्दात् वाडव शब्दात् यन् प्रत्ययः भवति तस्य समूहः इत्येतस्मिन् विषये अत्र यन् शब्दः तत्र प्रत्ययः नकारः वर्तते सस्वरार्थः इत्यादि सूत्रेण आद्युदात्तार्थं वर्तते। ब्राह्मणानां समूहः ब्राह्मण्यं, माडवानां समूहः माडव्यं, वाडवानां समूहः वाडव्यम् एवं रूपेण यन् प्रत्ययः अत्र नकारसिद्धसंज्ञकत्वात् अत्र इत्यादि सूत्रेण अत्र ब्राह्मण्य इति शब्दः माडव्य इति शब्दः वाडव्य इति शब्दः इति सर्वे शब्दाः अपि आद्युदात्तः भवन्ति। यन् प्रकरणे पृष्ठादुपसंख्यानं यन् प्रकरणे अर्थात यन् प्रत्यय विधान प्रकरणे यथा ब्राह्मण माडव वाडव शब्दाः गृहीताः सन्ति तथैव पृष्ठ शब्दोऽपि गृहीतः भवति। पृष्ठानां समूहः पृष्ठ्यः
एवं रूपेण एतस्यापि चिन्तनमत्र वर्तते। एवं अग्रे तावत् वार्तिकं भवति अह्ना खौ खः कृतौ, अर्थात अहन शब्दात् क्रतु विषये अत्र ख प्रत्ययः भवति। अह्नां समूहः अहीनः क्रतु, अत्र अह्नां समूहः अहन शब्दः अह्नां समूहः इति विषये अत्र अनेन वार्तिकेन अह्नः खौ कृतौ इति वार्तिकेन अत्र ख प्रत्ययः भवति। खस्य स्थाने ईन इति आदेशः भवति। अत्र वृद्धौ सत्यां टी लोपे भसंज्ञायां जातायां टी लोपे अहीन इति रूपं भवति। तेन अहीनः क्रतु, कर्तौ इति किम् आह्नः, क्रतु अर्थः यदा न भवति अत्र अण् प्रत्ययः भवति तस्य समूहः इति सूत्रेण तेन आह्नः इति रूपं निष्पद्यते। खण्डिकादिषु दर्शनाद् आय् भवति। खण्डकादिगणेपि एतस्य पाठात् तत्र अय् प्रत्ययः कथितः वर्तते। एवम् अग्रे वार्तिकं वर्तते पर्ष्वाणस् वक्तव्यः। पर्षु शब्दात् णस् प्रत्ययस्य विधानं भवति। पर्षूणां समूहः पार्श्वम् इति अत्र एतस्य रूपं वर्तते। पदसंज्ञात्वात् तत्र गुणो न भवति। परशूनां समूहः इति विग्रहे अत्र परशु शब्दात् तत्र अणस प्रत्ययः भवति। अणस् इत्यत्र अस् इत्येव अवशिष्यते। अत्र णित्वात् अत्र आदिवृद्धिः भवति। तेन पार्षु अ इति भवति। यडि सति पार्श्व, स्वादिकारि सति पार्श्वम् इति रूपं जायते। अत्र पदसंज्ञा हेतुः हि अत्र सित् प्रत्ययः वर्तते, अतः तस्य पदसंज्ञा भवति सिति च इति सूत्रेण। तो पदसंज्ञकत्वात् अत्र गुणः न भवति। अतएव और गुणः इति सूत्रेण अत्र गुणः न भवति। तेन पार्श्वम् इत्येव रूपं जायते। वातादूलः, अत्र वात शब्दात् अत्र तस्य समूहः इत्यर्थे अत्र ऊल इति प्रत्ययः भवति। वातानां समूहः वातूलः एवं रूपेण अत्र एतस्य रूपं सिद्ध्यति। अत्र ऊल प्रत्यय वात शब्दात् ऊल प्रत्ययः बहुसंज्ञा कृते सति तकार घटकस्य अकारे सति इति रूपे वर्णसम्मेलने वातुल इति रूपं जायते। स्वादिकार्ये वातुलः एवं रूपेण अत्र ब्राह्मण माणव वाडवाद्यन् इति सूत्रस्य तत्रस्थ वार्तिकानां च व्याख्यानम् अत्र वर्तते। अधुना वयं विचारयामः भाष्यदृष्ट्या कीदृशः विचारः अत्र वर्तते। अत्र भाष्यकारः पूर्वमेव चिन्तयति यत् किमर्थं ब्राह्मणादिभ्यो यन् विधीयते न यय प्रकृतः सोऽनुवर्तिष्यते। अत्र यन् प्रत्ययस्य विधानस्य का आवश्यकता। यतोहि केदाराद् यय च इति सूत्रात् अत्र यय प्रत्ययस्य अनुवृत्ति स्यात्। तो यय प्रत्ययस्य यदा अनुवृत्ति स्यात् तर्हि तेन अत्र यय प्रत्ययः स्यात्। किमर्थम् अत्र यन् प्रत्ययस्य विधानं क्रियते इति अत्र प्रश्नः भवति। किमर्थं ब्राह्मणादिभ्यो यद्विधीयते न यः प्रकृतः सः अनुवर्तिष्यते। उच्यते न हि अस्ति विशेषः ब्राह्मणादिभ्यो यनो वा ययो वा तदेव रूपं स एव स्वरः। यतोहि ब्राह्मण शब्दः, मानव शब्दः, वाडव शब्दः एते सर्वेपि शब्दाः तत्र स्वयमेव तेषां तत्र आदिस्वरः वृद्धः वर्तते। अतः यय इति प्रत्यये कृते सत्यपि अत्र ब्राह्मण्यं माणव्यं वाडव्यम् इति रूपं स्यात्। यन् प्रत्यये कृते सत्यपि अति ब्राह्मण्यं माडव्यं वाडव्यम् इति रूपं स्यात्। तत्र न तु रूपे भेदः न च स्वरे भेदः। स्वरे भेदः कथं नास्ति। यतोहि इनित्यादिर्नित्यमिति सूत्रेण यः आद्युदात्तता भवति स नकारित्संज्ञकस्यापि भवति ञकारित्संज्ञकस्यापि भवति। तेन स्वरे भेदः अपि नास्ति। पुनः अत्र यन् इति पृथक्तया प्रत्ययकरणस्य का आवश्यकता। अग्रे भाष्यकारः कथयति
एवं तर्हि सिद्धे सिद्धि यद ब्राह्मणादिभ्यो यनम स्यात् शास्ति तद्यापिति आचार्यः अन्येभ्योऽपि अयं भवति। तात्पर्यं किम्? चेद यं प्रत्ययः स्यात् तर्हि एवं भूताः ये शब्दाः येषाम् आदि अच् वृद्धः नास्ति तत्र यं प्रत्यय विधानेन तत्र आदि वृद्धौ सत्यां तत्र रूप विकृति स्यात्। किन्तु मा ब्राह्मण माडव वाडव शब्दाः एते सर्वेपि शब्दाः तत्र आदि आद्यच वृद्धाः सन्ति, फलतः अत्र न कश्चन दोषः। अतएव अत्र यन प्रत्ययस्य यद् विधानम् अत्र पृथक्तया कृतं वर्तते तेन ज्ञायते अन्यस्मादपि प्रातिपदिकात् यन प्रत्ययस्य विधानं भवति। अतएव अन्येभ्योऽपि अयं भवति इति अनेन ज्ञायते। तत्र प्रश्नः भवति किमेतस्य ज्ञापने प्रयोजनम्, एतस्य ज्ञापने किं प्रयोजनं वर्तते? तदा उच्यते यन् प्रकरणे पृष्ठादुपसंख्यानं चोदयिष्यति तन्न कर्तव्यं भवति। अग्रे तत्र वार्तिककारः पृष्ठाच्चेति वक्तव्यम् एव रूपेण तत्र पृष्ठशब्दात् तस्मिन् विषये विचार्यते। अतः अत्र यन् प्रत्ययः एव अन्यथा पृष्ठ इति शब्दात् यदा ञ प्रत्ययः स्यात् तदा आदिवृद्धौ सत्यां पार्ष्ठ्यम् इति रूपं स्यात्। इष्यते तु पृष्ठ्यम् इति रूपम्। अस्माद् हेतोः अत्र यन् प्रत्ययः अत्र पृष्ठशब्दात् यन् प्रत्यय विधानार्थम् अत्र यन् इति प्रत्ययः कृतः वर्तते। केदाराद् यञ् च इति सूत्रात् अत्र यञ् इति प्रत्ययस्य अनुवृत्तिर्न भवति इति एव रूपेण अत्र चिन्त्यते। एवं अग्रे तत्र विचारः भवति यन् प्रकरणे पृष्ठादुपसंख्यानम् एतद् वार्तिकस्य आवश्यकता न भवति। यन् प्रकरणे पृष्ठादुपसंख्यानं कर्तव्यं पृष्ठान् स्वः पृष्ठ्या षडः अत्र एतस्य आवश्यकता न भवति। एवं रूपेण महाभाष्यस्य तत्र अतीव शोभनं चिन्तनं वर्तते। अग्रे तावत् सूत्रं वर्तते ग्राम जन बन्धुभ्यस्तल्। एतस्य सूत्रस्य विषये काशिकाकारः वदति यत् ग्रामादिभ्यस्तल् प्रत्ययो भवति तस्य समूहः इत्येतस्मिन् अर्थे। अर्थात् ग्राम जन बंधु सहाय एतेभ्यः शब्देभ्यः तस्य समूहः इत्यर्थे तल प्रत्ययस्य विधानं भवति। अत्र ग्रामाणां समूहः ग्रामता, जनानां समूहः जनता, बन्धूनां समूहः बन्धुता, सहायानां समूहः सहायता एवं रूपेण एते शब्दाः सिद्ध्यन्ति। अत्रैव गजाच्चेति वक्तव्यमिति वार्तिकमपि वर्तते। गजानां समूहः गजता एवं रूपेण काशिका ग्रन्थे व्याख्यानम् एतस्य सूत्रस्य समायातम्। भाष्ये तावत् एतद् विषये उच्यते गज सहायाभ्यां च एतद् विषये। यतोहि सूत्रं तत्र एवमस्ति अत्र काशिकाकारः अत्र ग्राम जन बंधु सहायेभ्यस्तल इति सूत्रं स्वीकृतवान्। भाष्यकारः ग्राम जन बंधुभ्यस्तल इत्येव सूत्रं स्वीकृतवान्। अत्र सहाय इति शब्दः अत्र अधिकः वर्तते काशिका ग्रंथ सूत्र पाठे इति वक्तव्यम्। अतएव भाष्यकारः अत्र गज सहायाभ्यां चो इति वार्तिकम् अत्र उपन्यस्यति। किन्तु काशिकाकारः एतस्मिन् विषये केवलं गजाच्चेति वक्तुम् इत्येव वार्तिकम् अत्र उपन्यस्तवान् इति भेदः भवति काशिका ग्रन्थे अथ च भाष्य ग्रन्थे। गज सहाभ्यां चेति वक्तव्यं गजता सार्थात् गज शब्दात् सहाय शब्दादपि तस्य समूहः इत्यर्थे अत्र तल प्रत्ययस्य विधानं करणीयं। तेन गजानां समूहः गजता
सहायानां समूह सहायता इति शब्दः भवति। अत्रैव अन्नः खोः इति वार्तिकम् पठितं वर्तते। तत्र काशिकाकारः तत्र अयम् एतद्वार्तिकं तत्र ब्राह्मणमाणवाद्यध्यन् इति सूत्रविषये पठितवान् आसीत्। अत्र ख प्रत्ययते अन्नां समूहः अहीनः, अत्र कृतु विषये अयं स्वरूपं भवति। अग्रे अतएव क्रतौ इति वार्तिकं वर्तते। क्रतौ इति वक्तव्यम् इयमाभूत् तत्र आह्नायः धूतपाप्मानः भास्कराजित मृत्यवः। तो अत्र आह्ना इति, तो आह्नां समूहः आह्नः इति भवति, तत्र आह्ना इति जायते। तो एवं रूपेण अत्र तथा दर्शनात् एतस्य विषये अत्र अयं विचारः समागतः। अग्रे तावत् वार्तिकं वर्तते पार्श्वाः सण्। परशु शब्दात् सण् प्रत्ययः भवति। परशूनां समूहः पार्श्वं। पार्श्व इति शब्दस्य सिद्धिविषये तत्र वयं तत्र पूर्वं चिन्तनं कृतवन्तः। यदि सण् क्रियते इति संज्ञा न प्राप्नोति एवं तर्हि णस् इति वक्तव्यः। अत्र एवं वर्तते पार्श्वः सण् वक्तव्यः, यतोहि अत्र वार्तिकं पार्श्वः सण् इति कथितं वर्तते। सण् प्रत्यय कृते सपि तत्र पार्श्व इति रूपं जायते। सकार से संज्ञायां जातायां परशूनां समूहः पार्श्व। अत्र भाष्यकारः कथयति परशूनां समूहः पार्श्वम् इति रूपं सण् प्रत्यय कृते सति कथं भवितुमर्हति। तत्र कः दोषः तदुच्यते। सण् प्रत्ययः क्रियते तर्हि अत्र सकारस्य इति संज्ञा कथं भवितुमर्हति। यतोहि अत्र यः सकारः वर्तते दन्तसकारः, तालव्यषकारस्य इति संज्ञा तु तत्र लशक् तद्धित इति सूत्रेण भवति। तत्रापि तद्धित प्रत्ययस्य तत्रापि न भवति। एवमेव श प्रत्ययस्य तत्र श इत्यस्य मूर्धन्यषकारस्य शः प्रत्ययस्य इति संज्ञा भवितुमर्हति, किन्तु दन्तसकारस्य संज्ञा कथं भवितुमर्हति। अतः सण् इति न वक्तव्यम्, अपि तु णस् इति वक्तव्यम्। तो यदि सण् क्रियते इति संज्ञा न प्राप्नोति एवं तर्हि णस् वक्तव्यः। अतएव अत्र वार्तिके पार्श्वाः णस् इति अतएव रूपेण तत्र वार्तिकं करणीयम्। तेन परशु शब्दात् अत्र णस् प्रत्ययः भवति। ण इत्यस्य चुटु इति संज्ञायां जातायाम् आदवृद्धौ च सत्याम् अत्र णस् इति सिति च इत्यनेन तत्सस्य पदसंज्ञापि भवति। पदसंज्ञायाः सत्त्वात् अत्र तेन अत्र किं भवति, अत्र गुणः न भवति। और गुणः इति सूत्रेण तेन पार्श्वम् इति अन्यथा पार्श्वम् इति रूपं स्यात्। एवं चिन्तनम् अत्र जातम्। अग्रे तावत् सूत्रं वर्तते खण्डिकादिभ्यश्च। खण्डिकादिभ्यश्च इति सूत्रविषये काशिकाकारोऽपि बहु चिन्तयति। सः कथयति खण्डिका इत्येवमादिभ्यः शब्देभ्यः अय प्रत्ययः भवति तस्य समूहः इत्येतस्मिन् विषये। अर्थात् खण्डिकादिगणे ये शब्दाः पठिताः सन्ति तेभ्यः शब्देभ्यः अत्र तस्य समूहः इति विषये अय प्रत्ययः भवति। आद्युदात्तर्थम् अचित्तार्थं च वचनम्। एतस्य सूत्रस्य का आवश्यकता वर्तते। अत्र यः अय प्रत्ययः सः अनुदात्तादे रै इति सूत्रात् तत्र अय प्रत्ययस्य अनुवृत्तिर्भवति। तो अनुदात्तादे रै इति सूत्रादेव अय प्रत्ययः स्यात्। किमर्थम् एतद् वचनं। तदा उच्यते आद्युदात्तार्थम्
यह शब्दः आद्युदात्त तत्र आद्युदात्तार्थम अर्थात आद्युदात्त विधानार्थम आद्युदात्तार्थम नाम ये शब्दाः आद्युदात्ताः सन्ति तेभ्यः अनुदात्तादेर इति सूत्रेण अय प्रत्ययः न भवितुमर्हेत् एतदर्थम एतत् सूत्रं खण्डिकादिभ्यः इति सूत्रं वर्तते अतः आद्युदात्तार्थम अचित्तार्थम च यतो चित्तार्थे अत्र एतस्य प्रवृत्तिर्न भवेत् एतदर्थम् खण्डिकानां समूहः खाण्डिकं बाडवानां समूहः बाडवम् क्षुद्र मालव शब्दः अत्र पठ्यते क्षुद्र शब्दस्यापि पाठः मालव शब्दस्यापि पाठः वर्तते तेन क्षुद्रकाश्च मालवाश्च इति क्षत्रियद्वन्द्वः क्षुद्रकाः मालवाः एते क्षत्रियाः सन्ति क्षुद्रकानां समूहः अत्र वर्तते क्षौद्रकम् एवं मालवानां समूहः मालवकम् इति रूपं जायते तथा पूर्वेणापि अयसिद्धे यद्यपि यत्र क्षुद्रशब्द मालव शब्दात् अत्र अनुदात्तादे रण इति सूत्रेणापि अय प्रत्ययः सिद्धः किन्तु अत्र गोत्रभूय चाधना गोत्रभूय बाधनार्थ अत्र पूर्व सूत्रे यदागतम् आसीत् गोत्रोष्टो इत्यादि सूत्रं तस्मात् अत्र भूय प्रत्यस्य बाधनार्थम अत्र खण्डिकादिभिः सूत्रे अत्र एतेषां पाठः वर्तते तत्र प्रश्नः भवति ननु च परत्वात् अया भूय बाधिष्यते न च गोत्र समुदायो गोत्रं न च तदन्त विधिरत्रास्ति अर्थात् परत्वात् अया भूय प्रत्यस्य बाधा भविष्यति न च गोत्र समुदायः गोत्रं भवितुमर्हति अतः अत्र तदन्त विधिरपि नास्ति एवं तर्हि एतद् ज्ञाप्यते भूय पूर्व विप्रतिषेधः अत्र भूय पूर्व प्रतिषेधः सामूहिक विधि अस्ति भूय विषये अत्र पूर्व प्रतिषेधः भवति अर्थात् पूर्व प्रतिषेधेन अत्र भूय प्रत्ययः अय प्रत्ययं बाधते सामूहिकेषु च तदन्त विधि अपि भवितुमर्हति अत्र प्रयोजनं किं वर्तते औपगमकं कापटमम् इति भूय भवति वानहस्तिकं गौधेनुकम् इति तदन्त विधि भवति अतः एतेपि सिद्धः भवति अग्रे तावत् क्षुद्रकमालवात् इत्येतावता योग विभागेन पूर्वनिषेधः तदन्त विधिश्च ज्ञापितः पुनः अस्यैव नियमार्थम् उच्यते सेना संज्ञायाम् इति सूत्र विषये तेन अत्र क्षुद्रक शब्दात् मालव शब्दात् सेना संज्ञायाम् एव अय प्रत्ययः भवति अन्य विषये न भवति तेन क्षौद्रकाणां मालवानां समूहः तेन तत्र सेना तत्र क्षौद्रक मालवकानां सेना इति क्षौद्रक मालवी सेना अत्र अय प्रत्यये क्षुद्रकाणां मालवकानां सेना मालवानां सेना ये क्षौद्रक मालवी सेना अत्र अय प्रत्ययः भवति ङि प्रत्ययस्य सति क्षौद्रक मालवी सेना इति भवति क्षौद्रक मालवकम अन्यत क्षौद्र मालवकम अन्यथात् अय गुय प्रत्यय सति तस्य स्वरूपम् अग्रे भवति एतत् तत्र वार्तिकम् अपि वर्तते श्लोकवार्तिकं भाष्येऽपि एतस्य व्याख्यानम् अग्रे वर्तते अय सिद्धि अनुदात्तादेः कोऽर्थः क्षुद्रकमालवता अनुदात्तादिमादाय क्षुद्रकमालव शब्दात् अय सिद्धि स्यात् किमर्थम् खण्डिका दिव्य सूत्रेण अय प्रत्ययस्य विधानं गोत्राद् भूय न च तद् गोत्रं तदन्तान्न सर्वतः अत्रात् गोत्राद् भूय प्रत्ययः स्यात् उच्यते तत्र गोत्र समूहः गोत्रः न भवति अतः गोत्रः अपि न भवति एतद् विषये तदन्त विधिरपि तदन्त विधिः अपि न स्यात् ज्ञापकं स्यात् तदन्तत्वे तथा चापि शले विधि किन्तु ज्ञापकात् तत्र गोत्र अत्र भूय प्रत्ययः पूर्वविषये तदन्तत्वे अत्र तदन्त विधिः अपि स्यात् यथा आपि शल विषये अत्र विधिः भवति सेनायां नियमार्थं च बाध्येत चाय भूया तो सेनायां नियमार्थम अत्र अय प्रत्ययः भूय प्रत्ययेन बाध्यते तेन अत्र खण्डिका इति शब्दः अत्र खण्डिका गणे केषां केषां पाठः इति उच्यते खण्डिका बडवा क्षुद्रक मालवा सेना संज्ञायां भिक्षुकः शुक उलूक श्वन युग आहन वरत्रा हलबन्धा एते शब्दाः अत्र खण्डिकादिगणे पठिताः वर्तन्ते इत्थम् एतस्य सूत्रस्य व्याख्यानं काशिका ग्रन्थे आयाति अधुना तावत् वयं खण्डिकादिभिः सूत्र विषये भाष्ये व्याख्यानं पश्यामः
अत्र भाष्यकारः कथयति खंडिका शुकोलूक एते शब्दाः वर्तन्ते, अर्थात् किमर्थकं खंडिकादिषु उलूक शब्दः पठ्यते। खंडिका शुक उलूक एते शब्दाः वर्तन्ते। अत्र खंडिकादिगणे अत्र उलूक शब्दस्य पाठः किमर्थः वर्तते? उच्यते न अनुदात्ते इत्येव सिद्धम्, अर्थात् अनुदात्ते इत्येव न सिद्धम्। उच्यते न सिद्ध्यति। चाश उलूकयो छान्दस्य आद्युदात्तः, अर्थात् चाश शब्दः उलूक शब्दः एते छान्दसत्वात् आद्युदात्तः वर्तन्ते। अतः आद्युदात्तः यदा सन्ति तर्हि अनुदात्तादयः न स्युः अस्माद्हेतौ तत्र अनुदात्तादेरः इति सूत्रेण अय प्रत्ययस्य प्राप्तिर्नास्ति। चार्षेण दीविनः यदुलूको वदति, अत्र चार्षेण इति अत्र शब्दः आगतः वर्तते। अत्र चाषेण, क्षमतां, चाषेण किकिदीविनः, अत्र चाषेण इत्यत्र चाष शब्दः आद्युदात्तः कथितः वर्तते। यदुलूक इत्यत्रापि उलूक शब्दः आद्युदात्तः वर्तते। नैतयोश्छन्दः सामूहिको दृश्यते। अग्रे भवति अत्र सामूहिकः एतयोः छन्दसि प्रयोगः न दृश्यते। यत्र च दृश्यते तत्रैव अनुदात्तादि, अर्थात् यत्र अया तत्र चाष शब्दः उलूक शब्दः अत्र अनुदात्तादि वर्तते तत्रैव अय प्रत्ययः स्यात्, अन्यत्र न स्यात्। नेतयोश्छन्दः सामूहिकः दृश्यते, यतो हि सामूहिकः प्रयोगः तादृशः न दृश्यते इत्यर्थः। यत्र च दृश्यते तत्र अनुदात्तादिरः सूत्रेण अत्र अय प्रत्ययः स्यात्। खंडिकागणे एतस्य पाठस्य का आवश्यकता इति प्रश्नः। उच्यते एतदपि नास्ति प्रयोजनम्, एतदपि प्रयोजनं नास्ति। कथं? बहुवचनान्तानां च सामूहिकः, बहुषु च लोक, बहुवचनानां समूह भवति। बहुत्व विवक्षायां त्रय्यायोषे सूत्रेण लुक् स्यात्, तर्हि कथम् अत्र यन्तं तत्र स्वरूपं स्यात्? तत्र लुक् कृते अनुदात्तादिः इत्येव स्यात्। यदा अनुदात्तिः तदा तत्र अय प्रत्ययः स्यात्। उच्यते गोत्रे लघुच इति अलुक् प्राप्नोति। गोत्र लघुच सूत्रेण अत्र अलुक् स्यात्। अलुक्त्वात् अत्र आद्युदात्तः भवेत्, तर्हि अनेन अनुदात्तादेरः सूत्रेण प्रत्ययस्य प्राप्तिः न स्यात्। तदर्थं खंडिका गणे एतस्य पाठः इति समाधानम् अत्र दत्तं वर्तते। तदा उच्यते भगवता भाष्यकारेण अय सिद्धिः अनुदात्तादे कोऽर्थः क्षुद्रकमालवात्। अनुदात्तादेरः इति सूत्रेण अत्र अय सिद्धः। क्षुद्रकमालक शब्द खंडिकादिषु कथं पठ्यते? उच्यते गोत्राश्रयः भूय प्राप्तः तद्बाधनार्थं। गोत्राश्रयः अर्थात् गोत्रोष्ट इत्यादि सूत्रेण अत्र भूय प्राप्तिर्भवति, तन्न स्यात्। एतदर्थम् अत्र खंडिकादिगणे अनयोः पाठः वर्तते। तदा उच्यते गोत्राद् भूय न च तद्गोत्रम्, अत्रात् गोत्रवाची अयं भूय भवति। अत्र एतद् शूद्रकमालक इति सामूहिकः शब्दः, गोत्रसमुदायः गोत्रः न भवति। अतः गोत्रसमुदायः अत्र गोत्रग्रहणे तस्य ग्रहणमेव न स्यात्। तर्हि कथम् अत्र भूय प्रत्ययः भूय प्रत्ययेन अय प्रत्ययस्य बाधः स्यात्? तद् यथा जनपदसमुदायः यथा जनपदशब्देन न गृह्यते, काशी कौसलीया एव रूपेण अत्र भूय प्रत्ययस्यापि ग्रहण अत्र गोत्रग्रहण अत्र भूय प्रत्ययस्य अत्र प्राप्तिः न स्यात्। तदा उच्यते तदन्त विधिना प्राप्नोति। अत्र जनपदान्तः शब्दः भवति, यथा अत्र काशी कौशले कौशल शब्दः, एवं रूपेण अत्रापि क्षुद्रमालव इत्यत्र क्षुद्रकमालव इत्यत्र मालवान्त शब्दः अत्र गोत्रान्तः शब्दः स्यात्। तर्हि गोत्रान्तत्वात् तत्र भवितुमर्हति। तदन्तान्न श्रुतः। उच्यते परिगणितेषु कार्येषु तदन्तविधि, परिगणितेषु तदन्तविधि न चेदं तत्र परिगण्यते, अतः तत्र न दोषः। उच्यते ज्ञापकात् तदन्तत्वे। एवं तर्हि ज्ञाप्यते आचार्यः भवति अत्र तदन्तविधि, अत्र तदन्तविधि स्यात्। तथा च आपिशलेर्विधिः, एवं च कृत्वा आपिशलेः आचार्यस्य विधिः उत्पन्नः भवति। धेनुः अनैकम् उत्पादयति। धेनूनां समूहः धैनुकम्, अर्थात् धेनु शब्दः तत्र अनै अर्थात् तत्र अय प्रत्यय भिन्ने अत्र क प्रत्ययस्य उपस्थितिः भवति। धेनूनां समूहः धैनुकम्।
तो अत्र ऐ क कम इति अर्थात अत्र भूय प्रत्यय क्षमताम् अत्र क प्रत्ययः भवति अनै इत्यत् अनै इति किमर्थम् अत्र धेनुरनैकम् उत्पाद्यते तथा अनै इत्यस्य किं प्रयोजनम् उच्यते अधेनूनां समूहः आधेनवम् अधेनूनां समूहः आधेनवम् अत्र ऐ प्रत्यय विधानार्थं तथा कृतं वर्तते अग्रे तावत् उच्यते सेनायां नियमार्थम् अथवा नियमार्थः अयम् आरम्भः शूद्रकमालव शब्दात् सेनायामेव भूय प्रत्ययः भवति अन्यत्र न भवति क्व माभूत् क्षौद्रकमालवकम् अन्यत् अर्थात् तत्र यथा सेना भिन्नार्थे केवलं समूहार्थे तत्र तस्य प्रयोगः भवति तत्र भूय प्रत्ययः भवति अन्यत्र अय प्रत्ययः भवति यदा बाध्येत वा अय भूया अथवा ज्ञाप्यति आचार्यः पूर्वोऽपि भूय परम् अयं बाधते पूर्वोऽपि भूय प्रत्ययः परम् अपि अय प्रत्ययं बाधते पूर्व प्रतिषेधात् तदा उच्यते न चोक्तं गोत्राद् भूय न च तद्गोत्रम् अर्थात गोत्राद् भूय प्रत्ययः भवति अत्र येषां समूहः गोत्रं न भवति नहीं गोत्राणां समूहः गोत्रं भवति इति पूर्वोक्तं तदा उच्यते तदन्त विधिना प्राप्नोति तदा उच्यते एतदपि शोभनं न कथनं वर्तते यतो हि तदन्तान्न सर्वतः तदन्तत्वात् सर्वत्र कार्यं न भवति तो ज्ञापकं स्यात् तदन्त ज्ञापकात् तदन्तत्वं भवति एवं तर्हि ज्ञापति आचार्य भवति हि तदन्त विधि इति कथं पुनः एतद् उभयं शक्यं ज्ञापयितुं भवति च तदन्त विधि च भूय प्रत्ययो भवति तदन्त विधिः अपि भवति उभयोः ज्ञापनं कथं भवितुमर्हति एतस्मिन् विषये भाष्यकारः समाददाति पूर्वश्च भूय परम अयं बाधते अर्थात तत्र यह पूर्वः उपदिष्टः भूय प्रत्ययः सः परम उपदिष्टमपि अय प्रत्ययं बाधते इति उभयस्य ज्ञापनं भवति तदन्त विधेः अपि ज्ञापनं भवति पूर्वश्च भूय प्रत्ययः परम बाधते एवं उभयस्य अत्र ज्ञापनं भवति एतद् विषये अग्रे तावत् भाष्यकारः कथयति अय प्रकरणे क्षुद्रकमालवात् सेना संज्ञायाम् अर्थात अय प्रकरण विषये क्षुद्रकमालव शब्दात् सेना संज्ञा विषये सेना यस्य संज्ञा वर्तते तद् विषये अत्र अय प्रत्ययः भवति तो क्षुद्रकाश्च मालवाश्च अनयोः समाहारः क्षुद्रकमालवम् क्षुद्रकमालवानां समूहः सेना क्षौद्रकमालवी एवं रूपेण क्षौद्रकमालवी सेना एवं रूपेण अत्र भवति प्रश्नः भवति क्व न अभूत् कुत्र भवति क्षौद्रकमालवकम् अन्यत् अर्थात् सेना भिन्नार्थे यत्र अर्थः गृहीतः भवति तद्विषये अत्र भूय प्रत्ययः भवति अय प्रत्ययः तत्र न भवति एवं रूपेण एतस्य सूत्रस्य अतीव सम्यक्तया व्याख्यानं भगवता भाष्यकारेण कृतम् अत्रैव विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।